पिता त्वमेव त्वमेव बन्धुः सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। धर्मक्षेत्रे कुरुक्षेत्रे समवेता जुजुत्सव मामका पाण्डवास्तैव किम कुर्वत सञ्जय। हस्तस्य भूषणं ज्ञानं सत्यकण्ठस्य भूषणं श्लोकस्य भूषणं शास्त्रं भूषणे कि प्रयोजनम्। देवी वण्टतेनैव चौरेणापि नान्यते दानेन न जाति विद्यारथ महाधनम्। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। पादस्पर्शङ्कराग्रे वसते लक्ष्मी करमध्ये सरस्वती करमूले तु गोविन्द प्रभाते करदर्शन समुद्रवसने देवी पर्वतासनमण्डले विष्णुपति नमस्तुभ्यं पादस्पर्शं क्षमस्व ब्रह्मा मुरारी त्रिपुरान्तकारी भानुश्च शिवो विसुता बुधश्च गुरुश्च शुक्र शनिराहुकेतव गुरुबन्धु सर्वे मम सुप्रभातं। सनत्कुमार सनकसन्दनं स्थानस्योऽपि भवनामि सक्त गुराणि रुद्र भुवनामि सक्त गुर्वन्तु सर्वे मम सुप्रभातम्। पृथ्वी सगन्धा सससात्माव साची।